गम श्री श्रीगणेशपञ्चचामरस्तोत्रम् नमो गणाधिपायते त्वया जगद्विनिर्मितं निजेच्छया च पाल्यते धुनावसे तव स्थितम् त्वमन्तरात्मकोऽस्यमुष्य तन्मयि स्थितः पुनीहि मां जगत्पतेऽम्बिकातनोज नित्यशाङ्करे गणेश्वरः कृपानि दीर्जगत्पतिः परात्परः प्रभुः स्वलीलया भव शिवान्मदावलानन गिरीन्द्रजातनो भवस्तमेव सर्वकर्म सुप्रपूजयन्ति देहिनः समाप्नुवन्ति चेप्सितं चतुःपुमर्थदायिभिश्चतुष्करैर्विलम्बिना सहोदरेण सोदरेण पद्मजाण्डसन्तते पदद्वयेन चापदां निवारकेण भासुरं भजे भवात्मजं प्रभुं प्रसन्नवक्त्रमद्वयं बलिष्ठमूषिकाधिराजपृष्ठनिष्टविष्टरप्रतिष्ठितं गणप्रबह पारमेश्च शोभितम् गरिष्ठमात्मभक्तकार्यविघ्नवर्गभञ्जने पटिष्ठमाश्रितावने भजामि विघ्ननायकम् भजामि सूर्पकर्णमग्रजं कुहस्य शङ्करात्मजं गजाननं समस्तदेव बृन्दवन्दितं महान्तराय शान्तिदं मतिप्रदं मनीषिणां गतिं श्रुतिस्मृतिस्तुतं गणेश्वरं मदीश्वरं यदङ्घ्रिपल्लवस्मृतिर्निरन्तराय सिद्धिदा यमेव बुद्धिशालिनः स्मरन्त्यहर्निशं हृदि यमाश्रितस्तरस्त्यलङ्घ्यकालकर्मबन्धनं तमेव चित्सुखात्मकं भवामि विघ्ननायकम् कराम्बुजैस्फुरद्पराभयाक्षसूत्रपुस्तकं शृणिं स बीजपूरकाब्जपाशदन्तमोदकान् गणाधिपः गिरीन्द्रजामहेशयोः परस्परानुरागजं निजानुभूतचित्सुखं सुरैरुपास्य दैवतं गुरुंगुहस्य गुरुं गुहस्य गजाननं भजाम्यहं न दैवमन्यमाश्रये गणेशपञ्चचामरस्तुतिं నిరంతరాయ సిద్ధిదం చిరంతనోక్తి సమ్మతం నిరంతరం గణేశ భక్తి శుద్ధ చిత్త వృత్తయ ఇది శ్రీ సుబ్రహ్మణ్య యోగి విరచిత శ్రీ గణేశ పంచచామర స్తుతి ఇప్పటి వరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు ఇలాంటి వీడియోల కోసం మా ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి బెల్ బటన్ ని యాక్టివేట్ చేసుకోండి